श्रीराम अष्टोत्र सतनामस्तोत्रम् श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकी जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तत्राणतत्परः वॉली प्रमदनों सत्य सत्यवाक्सत्यक्रम सत्यव्रतो व्रतधर सदा हनुमदाश्रि कौस करध्वंसीराधवदंडि विभीषण परित्राता हर कोदंडक है सप्ततालप्रभेता च दशक्रीव शिरोहरः जामदज्ञमहादर्पदलनस्ताडकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिशिरो त्रिमूर्तिस्त्रिगुणात्मकः ्रमसलोकाचारित्रकीर्तन हैक्षको दीदंडकार्यकर्तन है अहल्याशापमन पितृभक्त वरप्रद है जित जितक्रोधो जिता मित्रो जगद्गु रुक्षवानरसंगातीचिकूट समाश्रय है सर्जयिता धरान भरद मृतगोचारितः मायामारी च हन्ता च चा, महादेवो महाभुजः सर्वदेवस्तुतक् सौम्यो ब्रह्मण्यो मुनिसंतुतः महायोगी महाधारक् सुग्रीवेप्सितराज्यदः राज्यदः सर्व स्मृत आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरो दोत्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजि से राशि सर्वती मोहरी श्याम सुंदर सुर पीतवा पीतवासा सर्वयज्ञाधि यज्वा जरा मरण वर्जि विभीषण प्रतिष्ठाता सर्वावगुणवर्जित परमात्मा परम ब्रह्म सच्चिदानंद विग्रह परं ज्योति परं धाम पराकाश परात्पर परेश पारगक पारग सर्वदेवात्मगक पर अधिक श्लोका श्रीरामाष्टोत्तरशतं भवतापनिवारकम् सम्पत्करं त्रिसन्ध्यासु पटतां भक्तिपूर्वकम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाताय सीताय पतये नमः इति श्रीरामाष्टोत्रसतनामस्तोत्रं सम्पूर्णम्